ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। सर्वादौ अत्र सूत्रं पठितम् उपसर्गे रुवः इति। तत्र अकर्तरि च कारके भावे वा उपसर्गे उपपदे तत्र रुधातोः घञ् भवति इति सूत्रस्य अर्थः दृष्टः। संरावः इति साधितम्। उपसर्गः यदि नास्ति तदा तु रवः इति भवति इति च साधितम्। ततः अभिनिसस्तनःशब्दसंज्ञायाम् इति अग्रिमं सूत्रं तत्र षत्वविधायकं पठितम्। अभिनिस् इति अनयोः समुदायात् परतः स्तनधातोः सकारस्य मूर्धन्यादेशः नाम षत्वं भवति इति। अभिनिष्टानो वर्णः तत्र अभिनिस्तनति मृदङ्गः इति प्रत्युदाहरणं दृष्टं। प्रत्युदाहरणं च दृष्टं। ततः समियुद्रुदुवः इति अग्रिमं सूत्रं पठितं। समी इति उपपदे सति युद्रुदु एभ्यः घञ् इति प्रत्ययः भवति। संज्ञावः संद्रावः संदावः इति उदाहरणत्रयम् अत्र दृष्टं। ततः षिणीभुवोनुपसर्गे इति अग्रिमं सूत्रं पठितम्। अत्र षि अपि च नी आभ्यां धातुभ्यां परतः भूधातोः नैव षि नी भू एतेभ्यः धातुभ्यः अनुपसर्गे उपपदे सति नाम उपपदभूतः उपसर्गः नापेक्षितः इति कृत्वा घञ् प्रत्ययः भवति। श्रायः नायः भावः प्रत्युदाहरणानि तु प्रश्रयः प्रणयः प्रभवः। पुनः प्रभावः इति प्र इत्येतस्य भाव इत्यनेन प्रादिसमासेन प्रयोगः साधितः। पुनः राज्ञः नयः इति बाहुलकात् सिद्ध्यति इति च तत्र उक्तम्। ततः वौक्षुश्रुवः इति अग्रे सूत्रं पठितम्। वि इति उपपदे उपसर्गरूपे उपपदे सति क्षुधातोः श्रुधातोः च घञ् प्रत्ययः भवति। तत्र विक्षावः विश्रावः इति रूपद्वयं पठितं। दलकृत्यं तु क्षवः श्रवः इति पठितम्। ततः अवोदोर्नियः इति अग्रिमं सूत्रं पठितम्। तत्र अव अपि च उत् अनयोः उपसर्गयोः उपपदभूतयोः सतोः नीधातोः घञ् प्रत्ययः भवति। अवनायः उन्नायः इति उदाहरणद्वयं पठितम्। उन्नयः उत्प्रेक्षा इति बाहुलकाच्च साधितम्। ततः प्रेदृस्तुस्रुवः इति अग्रिमं सूत्रं पठितं। प्र इति उपपदे सति द्रु स्तु सृ एभ्यः घञ् इति प्रत्ययः भवति। प्रदावः प्रद्रावः प्रस्तावः प्रस्रावः इति पक्षे च द्रवः स्तवः स्रवः इत्यादीनि च उदाहरणानि दृष्टानि। ततः निरभ्योः पूल्वोः इति अग्रिमं सूत्रं पठितं। तत्र निरभ्यः पूल्वः नाम क्षन्तव्यः निरभ्यः इति न निरभ्योः इति
निर अभि इति नाम एतद् उपसर्गद्वयपूर्वकतया पू अपि च लु इति आभ्यां धातुभ्यां यथासङ्ख्यं घञ् प्रत्ययः भवति। तत्र निष्पावः, अभिलावः, दलकृत्यं तु पवः लवः इति दृष्टं। तदनन्तरम् उन्योर्ग्रहः इति सूत्रं पठितम्। उद् अपि च नि एतदुपसर्ग उपपदे सति गृ धातोः घञ् प्रत्ययः भवति। उद्गारः, निगारः, यदि एतद्वयं नास्ति तदा तु गरः इत्येव भवति। ततः कृधान्ये इति अग्रिमं सूत्रं पठितं। कृ इत्यस्मात् धान्यविषयकात् उन्योर्घञ् स्यात् इति अर्थः दृष्टः। उत्कारः निकारः धान्यस्य विक्षेपः इत्यर्थः। भिक्षोत्करः पुष्पनिकरः इति च प्रत्युदाहरणद्वयं दृष्टम्। ततः यज्ञे समिस्तुवः इति सूत्रं पठितं। यज्ञार्थे गम्यमाने समधातोः स्तुधातोः सम उपपदे स्तुधातोः घञ् प्रत्ययः भवति। संस्थावः पक्षे संस्तवः नैव यज्ञार्थाभावे संस्तवः इति दलकृत्यं नाम प्रत्युदाहरणं भवति। ततः प्रेस्त्रो यज्ञे इति अग्रिमं सूत्रं पठितं। तत्र प्र इति उपपदे स्त्रुधातोः अयज्ञार्थे गम्यमाने घञ् प्रत्ययः भवति। प्रस्तारः बर्हिषः प्रस्तरः मुष्टिविशेषः इति तु प्रत्युदाहरणं दृष्टं प्रस्तरः इति। ततः प्रधने वावशब्दे इति अग्रिमं सूत्रं पठितं। तत्र प्रथमं नाम विस्तारः। तस्मिन् गम्यमाने वि इति उपपदे सति धातोः घञ् इति प्रत्ययः भवति स्त्रू इति धातुरेव। तदेव विपूर्वात् स्तृणातेर्घञ् स्यात् अशब्दविषये प्रश्ने इति तत्र उक्तम्। अशब्दविषये प्रथने तत्र पटस्य विस्तारः इति उदाहरणं पठितं। तृणविस्तरः इति तु प्रत्युदाहरणं पठितं। ग्रन्थविस्तरः इत्यपि दलकृत्यत्वेन दृष्टम्। ततः छन्दोनाम्नि च इति एकं सूत्रं पठितं। तत्र स्त्रः इत्यनुवर्तते नाम स्त्री इति धातोः घञ् प्रत्ययः भवति छन्दोनामार्थे गम्यमाने। तत्र विष्टारपङ्क्तिः छन्दः विष्टारपङ्क्तिः इति उदाहरणं साधितं। ततः विस्तीर्यते अस्मिन् अक्षराणि इति अधिकरणे घञ् ततः कर्मधारयः नाम विष्टारपङ्क्तिः इत्यत्र कर्मधारयः भवति इत्युक्तम्। पुनः अत्र विष्टार इत्यत्र षत्वविधानार्थं छन्दोनाम्नि च इति अध्यायान्तरस्थं सूत्रमपि अत्रैव पठितं। विपूर्वस्य स्तृणातेर्घञन्तस्य सस्य षत्वं स्यात् छन्दोनाम्नि इति षत्वम् इति तत्र षत्वं च विहितम् इति एतावन्ति सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। प्रथने वावशब्दे वौ अशब्दे इति छेदः तदाह विपूर्वादिति छन्दोनाम्नि च विपूर्वात् स्त्रुधातोर्घञ् स्यात् अक्षरेयत्ता नाम अक्षरस्य इयत्तात्मकच्छन्दसः संज्ञायामित्यर्थः। शब्दविषयत्वात् पूर्वेण अप्राप्ते वचनं कर्मधारय इति विष्टरश्चासौ पङ्क्तिश्चेति विग्रहीति भावः। ननु सात्पदाद्योः इति निषेधात् आदेशसकाराभावाच्च कथमिह षत्वम् इत्यत आह छन्दोनाम्नीति वृक्षासनयोर्विष्टरः इत्युत्तरं सूत्रं। वेदप्रसिद्धसंज्ञायां विष्टरशब्दो निवाच्यते इत्यर्थः इति एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयमस्मत्क्रमे पञ्चमः पाठः उत्तरकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उत्तरकृदन्तप्रकरणस्यास्य तत्र षष्ठः पाठः
आरब्धः भवति। तत्र अग्रे सूत्रं पठनीयं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते। उदिग्रहः इति। तत्र उदि इति सप्तम्यन्तं भवति, ग्रहः इति पञ्चम्यन्तं भवति। ग्रह उपादाने इति धातोः निर्देशः अत्र वर्तते। ततः प्रकृते तदेव अकर्तरिचकारके संज्ञायाम् इत्यतः अकर्तरिकारके भावे इति सूत्रं पदरुजविषस्पृशो घञि इत्यतः घञि धातोः प्रत्ययः परश्च इमाः अनुवृत्तयः अत्र सम्बध्यन्ते। तत्र सूत्रार्थः स्पष्ट एव इति कृत्वा मूलेनोक्तः व्याख्यात्र उच्यमानः वर्तते। उदित्युपपदे ग्रहधातोः घञि इत्यर्थः कथयति ग्रहवृदृनिश्चिगमश्च इत्यपप्रत्ययस्य वक्ष्यमाणस्यापवादः। तर्हि तत्र उद्ग्राहः इति उदाहरणं साध्यते। विशेषेण कस्मिन् अर्थे इदं प्रयुज्यते इति तु द्रष्टव्यं वर्तते। व्याख्यात्रा किमपि उक्तं कोशं सकृत् पश्यामः, शब्दकल्पद्रुमे उद्ग्रहणम् इत्येव उच्यते। ऊर्ध्वीकृत्य कस्यचित् ग्रहणं विद्याविचारः इति भरतः इति अर्थचिन्ता अपि तत्र कोशे दृश्यते। अर्थचिन्तनम् इति भावः। ततः अग्रे सूत्रं भवति समिमुष्टौ। समीति सप्तम्यन्तं, मुष्टौ इत्यपि सप्तम्यन्तं प्रकृते उदिग्रहः इत्यस्मात् ग्रहः इत्यनुवर्तते। अन्याः अनुवृत्तयः अकर्तरिकारके भावे घञि धातोः प्रत्ययः परश्च इति पूर्वदेव अत्र लभ्यन्ते। सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति समित्युपपदे ग्रहधातोर्घञि स्यात् मुष्टिविषये धात्वर्थे गम्ये इत्यर्थः। तत्र मल्लस्य सङ्ग्राहः नाम मल्लस्य मुष्टेः सङ्ग्राहः नाम यथा गृह्णाति एकवारं मल्लः यथा गृह्णाति सम्यक्तया सः सङ्ग्राहः इत्युच्यते। इत्यस्ति मल्लस्य सङ्ग्राहः इति कथयति दृढग्रहणं मुष्टेरित्यर्थः नाम मुष्टेः दृढग्रहणम् इति भावः। मूले अग्रे कथयति मुष्टौ किं द्रव्यस्य सङ्ग्रहः। मुष्ट्यर्थः यत्र नास्ति तत्र तु ग्रहवृद्धिनिश्चितमश्चेति वक्ष्यमाणः अबेव नाम अप इति प्रत्ययः एव न तु घञि इति प्रत्यय नाम प्रत्ययभेदेन अर्थभेदः भवति। वस्तुतः अर्थभेदेन प्रत्ययभेदकल्पना इति वक्तव्यम्। अस्तु अग्रे सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति परिण्योः मूलं यदि पश्यामः तर्हि तत्र परिण्योर्नीणोर्द्यूताभ्रेषयोः इत्यस्ति सूत्रमग्रिमं। सूत्रस्य पदच्छेदं पश्यामश्चेत् तत्र परिण्योः इति एकं पदं भवति। परिश्च निश्च परिणी तयोः परिण्योः प्रायः सप्तमीविभक्तेः द्विवचनान्तः। परिण्योः नीणोः इत्यस्ति। तर्हि
नीश्च इणच कर्मविग्रह नीश्च इणच नीणौ तयोः नीणोः षष्ठी भवति षष्ठीविभक्ति द्विवचनान्तं पञ्चम्यर्थे षष्ठी स्याद् वा इति भाति पश्यामः द्यूताभ्रेषयोः द्यूतञ्च अभ्रेषश्च द्यूताभ्रेषौ तयोः द्यूताभ्रेषयोः एषापि सप्तमी एव स्यात् कर्तरिचकारके भावे पदरुजुविषस्पृशो घञि इत्यतः च घञि अनुवर्तते धात्वादयः च अधिकाराः वर्तन्ते सम्यक् व्याख्याता इंगितं करोति द्यूते अभ्रेषे चेति मूले आदौ सूत्रार्थं दृष्ट्वा गच्छामः कथयति परिपूर्वान्नयतेः नाम यथासङ्ख्यं नियमः अत्र उपतिष्ठते यथासङ्ख्यमनुदेशः समानं परिपूर्वान्नयतेः निपूर्वात् इणश्च घञ् स्यात् क्रमेण द्यूते अभ्रेषे च विषये द्यूतार्थे अभ्रेषार्थे च गम्यमाने अर्थयोः अपि यथासङ्ख्यनियमः अत्र बोद्धव्यः ज्ञातव्यः एवं खलु तर्हि उदाहरणं परिणायेन शारान् हन्ति इत्यस्ति खलु तर्हि समन्तात् नयनेन इत्यर्थः व्याख्याता किमपि कथयति वा कथयति द्यूतविषये नयने अभ्रेषविषये गमने च तत्र द्यूत इत्यनेन द्यूतविषयकं नयनम् अपेक्षितं नयनं नाम नेत्रमिति न नयनं नाम प्रापणमिति भावः विद्यमानादित्यर्थः अचोपवादः तर्हि इ अपि च नि अपि च इ एरच् इत्यनेन यः अच् प्राप्तः तस्य अयमपवादो भवति इति भावः शारान् अक्षान् अक्षार्थे शारशब्दः प्रयुज्यते इति पूर्वं पठितं खलु अक्षार्थे अपि प्रयुज्यते तर्हि परिणायेन शारान् हन्ति परिणायविशेषेण शारान् हन्ति नाम अक्षाः ये वर्तन्ते तान् हन्ति हन्ति नाम गतिमतः कुर्वन्ति क्षिपन्ति इति भावः एवं खलु द्यूतार्थः अत्र गम्यमानः स्यात् तर्हि परिउपसर्गपूर्वात् नी धातोः अच प्रत्ययः द्यूतार्थे क्षन्तव्यः घञ् प्रत्ययः द्यूतार्थे अचुन्यणितिनेन वृद्धिः भवति आयादेशः भवति परिणाय एवं खलु ततः अणत्वं भवति उपसर्गस्थाननिमित्तात् परतः विद्यमानस्य नकारस्य अणत्वं भवति परिणाय एवं खलु उपसर्गादसमासेऽपि णोपदेशस्य इति णत्वं प्रायः इति चिन्तयामि अस्तु आम् तर्हि कथयति समन्तात् नयनेन इति आं तर्हि उदाहरणस्य स्पष्टता जाता खलु नाम परिणायेन शारान् नाम परिणायविशेषेण नाम सम्यक्तया भ्रामयित्वा नीत्वा तत्र शारान् अक्षान् हन्ति नाम गतिमतः कुर्वन्ति अथवा क्षिपन्ति तत्र द्यूतपीठिकायां द्यूतक्रीडायै या पीठिका स्वीक्रियते तत्र इति भावः एवं खलु अग्रे किं कथयति एषोऽत्र न्याय इति व्याख्याता कथयति मूले एषोऽत्र न्यायः नाम उचितमित्यर्थः कथयति अभ्रेषेण वर्तनमित्यर्थः उचितार्थस्य अनपचारः अभ्रेषः तदाह उचितमिति अभ्रेषशब्दस्य अर्थं कथयन् अस्ति उचितार्थस्य अनपचारः नाम न अपचारः अनपचारः नाम सः उचितार्थः तत्र तिष्ठतु एव
तस्य अपचारः न भवतु, एवं खलु। तत्र उचितः इत्यपि अर्थः भवितुम् अर्हति। सामान्येन उचितः अभ्रेषः इत्यपि वक्तुं शक्यते। तर्हि तत्र न्यायः इति सिद्धि, नी इ घञ्, एवं खलु। ततः वृद्धिः जायते, नि नै अ घञः अ अवशिष्यते, आयादेशः नि तत्र ऐ, एवं खलु। नि नैव, नि आय अ, नि आय इति जातं, नि इत्यत्र इकारस्य यण्, न य आय न्याय इति सिद्ध्यति, एवं खलु। तर्हि न्यायशब्दसिद्ध्यर्थम् इदं सूत्रं परिण्योर्णीणोर्यूताभ्रेषयोः बुद्धौ स्थापनीयम्। अस्तु, ततः अग्रे मूले दलकृत्यम् उपस्थापयति। द्यूताभ्रेषयोः किं परिणयो विवाहः, तत्र पर्युपसर्गपूर्वकात् नी धातोः अच् प्रत्ययः भवति एरच् इत्यनेन, परिणय णत्वं भवति उपसर्गादसमासे पिणोपदेशस्य, अतः परिणयः इति रूपं सिद्धं भवति। न्ययो नाशः, अचि सति नाम नी धातोः अच् भवति, यणादिकं सर्वं पूर्ववद् भवति, वृद्धिरेव न भवति, अन्यत् सर्वं भवति, तस्य नाशः इति भावः। न्ययो नाशः इति दलकृत्यमपि प्रस्तुतम्। ततः अग्रिमं सूत्रमधुना पश्यामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। परावनुपात्यय इणः इत्यस्ति। परौ इति सप्तम्यन्तं भवति, अनुपात्यये इत्यपि सप्तम्यन्तं भवति, इणः इति तु पञ्चम्यन्तं भवति। सम्यक्। पदरुजविषस्पृशो घञ् इत्यतः घञ् अकर्तरिकारके भावे धातोः इत्यादयः च अधिकाराः यथावत् अत्रापि लभ्यन्ते। समीचीनम्। ततः सूत्रार्थः उच्यते। व्याख्यातारमादौ पश्यामः किं कथयति। परौ उपपदे इणधातोर्घञ् अनुपात्यये गम्यमाने। किं नाम अनुपात्ययं तद्द्रष्टव्यं। मूले कथयति क्रमप्राप्तस्य अनतिपातः अनुपात्ययः। क्रमेण यः प्राप्तः वर्तते तस्य अनतिपातः नाम अतिक्रमणं न जायेत, सः क्रमः तथैव अविच्छिन्नरीत्या अग्रे गम्यमानः स्यात्, सः अनुपात्यय इत्युच्यते। तत् उदाहरणेन इतोपि स्फुटी भविष्यति। कथयति व्याख्याता कथयति। अस्तु, व्याख्यातः तु सूत्रार्थः उक्तः एव, उदाह्रियते। तव पर्यायः, प्रयोगः कः साधनीयः, पर्यायः इति। परावनुपात्यये इणः, पर्यायशब्दः असकृतप्रयुज्यते अस्माभिः। एवं तत्र अर्थगाम्भीर्यं भवति, एवञ्च तत्र अनुशासनं भवति इत्यपि बुद्धौ स्थापयामः। तर्हि परि इ अर्थात् इण् घञ्, वृद्धिः परि ऐ आयादेशः, परि आया यणसन्धिः, पर्याय। व्याख्यातः तव पर्याय इति अनतिक्रमणमित्यर्थः, एवं खलु। नाम तव पर्यायः अधुना वर्तते, अत्र अनुपात्ययत्वं गम्यमानं वर्तते, नाम क्रमप्राप्तस्य अनतिपातः अत्र वर्तते। नाम तस्य क्रमः अस्ति अधुना, अतः तेन प्रवर्तितव्यम् अधुना, अतः तत्र यत्किमपि अतिक्रमणं न भवेत्, तस्य क्रमः अत्र नागच्छेत्
इति न भवेत् इति। एतादृशे अर्थे पर्यायशब्दः सिद्ध्यति इत्यर्थः। अग्रे अनुपात्य ये किं कालस्य पर्ययः अतिपातः इत्यर्थः। साक्षात् विपरीतार्थो भवति। इति विशेषः अस्ति एतत् सूत्रे। व्याख्याता कथयति किं कालस्य पर्यये इति अतिक्रम इत्यर्थः, तदाह अतिपात इति। अस्तु, अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। व्युपयोः शेतेः मूले सूत्रं पश्यामश्चेत् व्युपयोः शेतेः पर्याये इत्यस्ति। एवं किल? तत्र व्युपयोः इति सप्तमीविभक्तेः द्विवचनान्तं भवति, शेतेः इति पञ्चम्यन्तं भवति, पर्याये इति सप्तम्यन्तं भवति। शेतेः इति पञ्चम्यन्तम् इत्युक्तं खलु। विश्च उपश्च व्युपौ तयोः व्युपयोः अकर्तृजकारके भावे पदरुजविषस्पृशो घञि इत्यतः घञि धातोः इत्यादयः अधिकाराः च लभ्यन्ते। व्याख्याता सूत्रार्थं कथयति। वि उप इत्युपपदयोः शीङ् धातोः घञि स्यात्। पर्याये गम्ये अजपवादः पर्यायः प्राप्तावसरतः, प्राप्तस्य अवसरत्वं पर्यायः, पर्यायशब्दवाच्यः वाच्यम् अत्र वर्तते इति भावः। उदाह्रियते। तव विषायः विसर्गपूर्वकात् शी धातोः घञि वृद्धिः भवति, आयादेशादिकं सर्वं पूर्वदेव। तव अधुना शयनस्य क्रमः अथवा अवसरः वर्तते इति। तव राजोपशायः राज्ञः सविधे शयनस्य तव पर्यायः अधुना वर्तते इति भावः। पर्याये किं विषयः संशयः इति, तत्र तु अजेव भवति इति भावः। अच् भवति इति कृत्वा निमित्ताभावात् वृद्धिर्न जायते। गुणः भवति सार्वधातुकार्धधातुकयोः, अपि च अयादेशः भवति, तावदेव। ततः उपशयः समीपशयनम् इत्यपि उच्यमानं वर्तते। दलकृत्यत्वेनैव पर्यायार्थः नास्ति इति कृत्वा घञि न भवति इति भावः। सम्यक्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। हस्तादाने मूले पश्यामश्चेत् हस्तादाने चेरस्ते ये इति भवति सूत्रम्। तत्र हस्तादाने इति सप्तम्यन्तं पदं भवति, चेः इति पञ्चम्यन्तं भवति, अस्ते ये इति सप्तम्यन्तं भवति। तत्र हस्तेन आदानं हस्तादानम्, आदानं नाम ग्रहणं, दानम् इत्येतस्य विपरीतार्थः भवति। एवं खलु। तस्मिन् हस्तादाने तृतीया तत्पुरुषः। न स्तेयम् अस्तेयं तस्मिन् अस्तेये, स्तेयं च नाम चौर्यम् इति वयं जानीमः। चुरस्तेये। अन्यः अनुवृत्तिविचारः पूर्वदेव वर्तते। अकर्तरिकारके भावे पदरुजुविषस्पृशो घञि इत्यतः घञि धातोः इत्यादयः च अधिकाराः। व्याख्याता कथयति हस्तादाने गम्ये चिय धातोर्घञि स्यात्, न तु स्तेये इत्यर्थः। स्तेयार्थः तु नापेक्षितः। एवं खलु। व्याख्याता अग्रे कथयति ननु वृक्षशिखरमात्रमारुह्य
पुष्पावचयं करोतीत्यत्र अतिव्याप्तिमाशङ्क्याः प्रत्यासत्तिरिति मूले पश्यन्तु। हस्तादान इत्यनेन हस्तेन आदानः पुल्लिङ्गे स्वीक्रियमाणमस्ति, अस्तु, इत्यनेन प्रत्यासत्तिः आदेयस्य लक्ष्यते। आदेयस्य प्रत्यासत्तिरत्र लक्ष्यते इति भावः। अर्थात् प्रत्यासक्तिर्नाम सामीप्यम्, एवं खलु। हस्तादाने सप्तमी तत् हस्तादाने नाम इति पदेन नाम सप्तम्यन्तमेव वर्तते। प्रत्यासक्तिः सति आदेयस्य नाम आदेयं यद्ग्राह्यं वर्तते तस्य प्रत्यासक्तिः अपेक्षिता। व्याख्यातरा किमुक्तं? वृक्षशिखरमात्रमारुह्य पुष्पावचयं करोति इत्यत्र अतिव्याप्तिमाशङ्क्य नाम वृक्षस्य उपरि आरोहणं कृत्वा ततः परमपि पुष्पाणां चयनं कर्तुं शक्यते खलु। तत्रापि पुष्पाणां प्रत्यासक्तिरेव जायते खलु, नाम हस्तादाने इति जायते खलु। इति चेत् तथा न, आरोहणादिकम् अकृत्वैव साक्षात् अधः स्थित्वा भूमौ स्थित्वा एव हस्तेन साक्षात् आदानं यत्र जायमानं वर्तते सौकर्येण सरलतया प्रत्यासत्या सामीप्येन तत्रैव एतत् सूत्रं कार्यं करोति इति भावः। तत्र उच्यते पुष्पप्रचायः। तर्हि प्र इति उपसर्गपूर्वकात् ततः पूर्वं व्याख्यातारमपि पश्यामः किं कथ्यते। आदेयस्य पुष्पादिद्रव्यस्य भूमिस्थितपुरुषीयहस्तग्रहणयोग्य अवस्थितिरित्यर्थः। भूमौ स्थित्वैव पुष्पाणां ग्रहणं भवेत्, तादृशमेव हस्तादानम् अत्र अपेक्षितं। न तु वृक्षस्य उपरि आरोहणं कृत्वा तत्र विद्यमानम् एकमेकमपि यत् पुष्पं वर्तते तस्य सामीप्यं समवाप्य तत्र प्रचायः इति तादृशे अर्थे, नाम पुष्पचयनम् इति तादृशे अर्थे तु अत्र न भवति इति। आदेयस्य प्रत्यासक्तिः अत्र लक्ष्यते। अस्तु, तर्हि तत्र पुष्पप्रचाय प्र उपसर्गपूर्वकात् ची धातोः तत्र घञ् वृद्धिः आयादेशः प्रचायः अथवा उपसर्गनिर्बन्धः उपसर्गत्वे सति इति किमपि नात्र उक्तं यदि, तर्हि चायः इति पृथक् साधयित्वा ततः प्र इत्यनेन प्रादिसमासः वक्तव्यः, एवं खलु। परन्तु प्रपूर्वकात् चीतः नाम उपसर्गभूतम् उपपदं भवतु न भवतु इति यदि निर्बन्धः न भवति तर्हि उपसर्गस्य उपस्थितिः भवितुमपि अर्हति नाप्यर्हति, प्रयोगानुरोधेन तत् निर्णेतव्यं भवति। मूले कथ्यते हस्तादानेन किं वृक्षाग्रस्थानां फलानां यष्ट्या प्रचयं करोति। वृक्षस्य अग्रभागे ऊर्ध्वं क्वचित् तत्र तु हस्तादानं न भवति खलु, नाम साक्षात् हस्तेन एव आदानं न भवति खलु, यतः तावत्पर्यन्तं हस्तः न गच्छति खलु। अतः यष्टिं स्वीकृत्य यष्ट्या पुष्पस्य ग्रहणं करोति। अतः तत्र तु घञ् न भवति, तत्र तु प्रचयं करोति इत्येव वक्तव्यम्। अस्तेये किं नाम अस्तेये इति कुतः उच्यते? पुष्पप्रचयश्चौर्येण तत्र चौर्यं जायमानमस्ति। चौर्येण नयिष्यति, विक्रयणं करिष्यति, धनमर्जयिष्यति इति चौरप्रवृत्तिः तथा भवति खलु इति विशेषः। करोति इति शेषः पुष्पप्रचयं चौर्येण, परन्तु मूले तु पुष्पप्रचयम् इति न दृश्यते, पुष्पप्रचयः चौर्येण। तथा चेत् तत्र चौर्येण इति नाम चौर्यस्य द्वारा पुष्पचयं क्रियमाणं वर्तते इति अर्थः ग्राह्यः। देवदत्तः चौर्येण पुष्पप्रचयं करोति इति
चेत् पुष्पप्रचयस्य कर्मत्वमपि भवितुमर्हति, परन्तु मूले तथा न दृश्यते। अस्तु इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। निवास मूले पश्यामश्चेत् निवासच्चिति शरीरोपसमाधानेष्वादेश्चाकः इति दृश्यते सूत्रम्। सम्यक्। तत्र सूत्रस्य पदच्छेदं पश्यामः। निवासचिति शरीरोपसमाधानेषु इति सप्तमी विभक्तेः बहुवचनान्तं पदं भवति। आदेः इति षष्ठ्यन्तं भवति। च इति अव्ययं, कः इति प्रथमान्तं। प्रकृते अकृत्तरिचकारके संज्ञायाम् इति सूत्रं भावे इति सम्बध्यते मानव इति द्रष्टव्यं। पदरुजविषस्पृशो घञ् इति अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः। किञ्च विशेषः एषः हस्तादाने चेरस्तेये इत्येतस्मात् सूत्रात् चेः इत्यपि पदमत्र सम्बध्यते इति भावः। सम्यक्। तत्र व्याख्याता कथयति अकर्तरिचकारके इति भावे इति च अनुवर्तते। एवं भावे इत्यपि अनुवर्तते। बहुत्र मूले सूत्रार्थं पश्यामः। एषु चिनोतेः घञ् स्यात्। एवं खलु। एषु नाम अत्र एते अर्थः खलु। निवासः, चितिः, शरीरम्, उपसमाधानञ्च एते सन्ति। उदाहरणमुखेन एतेषाम् अर्थानाम् इतोपि स्फुटता भविष्यति, नाम अर्थस्फुटता भविष्यति। एषु चिनोते नाम एषु अर्थेषु गम्यमानेषु। एवं खलु। न तु एषु उपपदेषु गम्यमानेषु इति चिन्तयामि। पश्यामः। कथयति आदेश्च ककारः। तत् सूत्रे एव अस्ति खलु। चि धातौ आद्यः वर्णः कः भवति? चकारः भवति। तस्य चकारस्य स्थाने ककारः भवति इति भावः। उपसमाधानं राशीकरणम्। एवं खलु। कस्यचित् एकत्रीकरणम् उपसमाधानम् इत्युच्यते। तच्च धात्वर्थः। उपसमाधानं धात्वर्थः भवति। नाम यत्र विशेषः वक्तव्यः तत्र तदेव कथयन्नस्ति। अन्यथा निवासचिति शरीर इत्यादीनाम् अर्थः तथा स्पष्टः एव अस्ति इति कृत्वा नोक्तवान्। अग्रे वदेत् कदाचित् पश्यामः। अन्ये इति व्याख्याता कथयति। अन्ये इति मूले पश्यामः। अन्ये प्रत्ययार्थस्य कारकस्य उपाधिभूताः इति। उपसमाधानम् अतिरिच्य ये अन्ये विषयाः उक्ताः सन्ति निवासादयः, ते प्रत्ययार्थस्य कारकस्य नाम प्रत्ययार्थः यः कारकभूतः तस्य उपाधिभूताः वर्तन्ते। व्याख्याता कथयति निवासचितिशरीरात्मकाः अर्थाः इत्यर्थः। उपाधिभूताः इति नाम विशेषणभूताः इत्यर्थः। उपाधिर्नाम विशेषणभूताः एते वर्तन्ते इति भावः। अजपवादः नाम चिदधातोः एरचिति अच् प्राप्तः भवति, तस्यायम् अपवादः विशिष्टेषु एषु अर्थेषु गम्यमानेषु इति भावः। अतः अर्थसम्बद्धा स्पष्टता अत्र ग्रन्थकारेण कृता। अधुना एकैकम् अर्थमादाय तत्र उदाहरणं साधयिष्यामः। उदाहरणसिद्धिं वयं करिष्यामः। यद्यपि उदाहरणं प्रायः सर्वत्र समानमेव वर्तते। पश्यामः।
व्याख्याता कथयति काशीनिकाय इति मूले आदौ उक्तं किं निवासे नाम उदाहरणमुच्यते इति भावः काशीनिकायः। वस्तुतः अत्र पुस्तके असमस्तपदं दृश्यते काशीनिकायः तथा न इदं समस्तपदमेव काशीनिकायः। कोऽर्थः व्याख्याता निचीयते नाम अत्र अस्तु व्याख्यातुः अपि दर्शनात् पूर्वं निकाय इति रूपसिद्धिः तु स्पष्टा खलु। नीपूर्वकात् ची धातोः घञ् धातोः च चकारस्य ककारादेशः वृद्धिः आयादेशः निकायः इति भवति। कथयति व्याख्यातो निचीयते मोक्षः अत्र इति अधिकरणे घञ् काशी मोक्षार्जनस्य निवास इत्यर्थः। चजोः कुगण्यतोः इत्यस्य अव्यवहितयोः एव चजोः प्रवृत्तेः कत्ववचनं नाम च इत्यत्र चकारस्य कत्वं कुत्वं नाम चजोः कुगण्यतोः इत्यनेन कुत्वं न भवति इति भावः। एवं खलु अतः कत्ववचनमत्र उक्तं नाम तत्र अव्यवहितपरत्वमेव अपेक्षितं भवति इति भावः। तत्र व्याख्याता कथयति तत्र काशिकायां निवासे तावत् चिखल्लिनिकायः चितौ आकायम् अग्निचिन्वीत शरीरे तत्रापि उदाहरणानि दत्तानि सन्ति भवतः। काशीनिकायः इति तु कौमुदीस्थम् उदाहरणं। तर्हि तदेव नाम निचीयते मोक्षः अत्र इति अधिकरणे घञ् अत्र अयं भवति इति भावः। अकर्तरिचकारः इत्युक्तं खलु अतः अधिकरणे कर्तृभिन्नम् अधिकरणमपि भवितुमर्हति। तर्हि काशी इति मोक्षार्जनस्य स्थानविशेषः निवासविशेषः इति भावः। निवासार्थे वयम् इदं साधयन्तः स्मः खलु अतः एवं खलु। अग्रे चितिः अर्थात् चयनं तद्विषये उच्यते मूले चितौ आकायम् अग्निं चिन्वीत इत्यस्ति। कथयति आचीयते इति कर्मणि घञ् आचीयते इति आकायम् आकायः कः अग्निः तम् आकायम् चेतव्यः यः अग्निः तम् आकायम् अग्निं चिन्वीत नाम तस्य चयनं कुर्वीत इति भावः। सम्यक् अतः चित्यर्थे अपि उदाहरणम् इदं दृष्टम्। अग्रे वर्तते शरीरं शरीरार्थः मूले सूत्रे तत्र कथयति व्याख्याता शरीरे इति उदाहरणसूचनमिदं मूले उक्तवान् खलु शरीरे कथयति चीयते अस्मिन्नस्थ्यादिकम् इति कायः इत्युच्यते न वा यस्मिन् अस्थियादीनां सङ्ग्रहः अस्ति सः कायः इत्युच्यते। तर्हि किमपि नास्ति ची धातोः घञ् धातोः चकारस्य ककारः वृद्धिः आयादेशः कायः इति सिद्ध्यति। सम्यक् ततः निवासचिति शरीरोपसमाधानेष्वादेश्चकः समूहे इति तत्र उपसमाधानं राशीकरणं नाम समूहीकरणम् अथवा समूहः इत्यपि अर्थः भवति। तद् व्याख्याता कथयति समूहे इति उपसमाधानस्य उदाहरणसूचनं किमुक्तं मूले
गोमयनिकायः कथयति व्याख्याता निचीयते राशीक्रियते इति भावे घञ् इति भावः खलु। तर्हि इदमपि उदाहरणमत्र सिद्धं भवति। गोमयं यद् वर्तते तस्य समूहविशेषः अथवा उपसमाधानं तत्र वर्तते इति भावः। व्याख्याता अग्रे कथयति ततः पूर्वं मूले दलकृत्यमस्ति तत् पश्यामः। एषु किं चयः, एते अर्थाः यदि न भवन्ति तदा तु चयः इत्येव भवति। अग्रे कथयति ननु निवासचितिशरीरोपसमाधानेषु चः का इत्येव वस्तुतः सूत्रं कथमस्ति। निवासचितिशरीरोपसमाधानेष्वादेश्च नाम आदेः च कः नाम आदिः यः वर्णः धातोः तस्य कर्तुं भवति। किमर्थं गौरवं कर्तव्यं। निवासचितिशरीरोपसमाधानेषु चः का इत्येव खलु वक्तुं शक्यते। कथयति चकारस्य ककारः इति अर्थलाभात् इत्यतः आह अत्र पूर्णविरामः न स्थापनीयः, अर्धविरामः स्थापनीयः इत्येवास्तु एतदनन्तरम् इति भावः। यतः अत्र वाक्यपरिसमाप्तिर्नास्ति नाम इतो वक्तव्यमस्ति तत्र। कथयति चकारस्य ककारः इत्यर्थलाभात् इति वक्तव्यमस्ति इति भावः। इत्यतः आह चः कः इति वक्तव्यः इति मूले इति वक्तव्ये इति मूले पश्यामः। चः कः इति वक्तव्ये आदेः इत्युक्तिः यङ् लुक्यादेरेव यथा स्यात् एवं खलु। यङ् लुकि तु तस्य द्विधा रूपं लभ्यते खलु। अभ्यास द्वित्वद्वारा अभ्यासः एकः लभ्यते, अभ्यासोत्तरखण्डं च अन्यत् लभ्यते। अतः यङ् लुकि सति आदेः एव स्यात्, अभ्यासात् उत्तरखण्डस्य चकारस्य कर्तुं यथा न स्यात् तदर्थम् आदेः इति ग्रहणं। कोऽर्थः किमुदाह्रियते कोमयानां निकेचायः पुनः पुनः राशीकरणमित्यर्थः। पुनः राशीकरणमित्यत्र रोरि ढ्रलोपे पूर्वस्य दीर्घः इति वदन्ति। व्याख्याता कृतवती अत्र रोरि इति ढ्रलोपे इति दीर्घः। अस्तु अस्तु अस्तु। तर्हि तत्र यङ्लुवन्तः धातुः चेचि इति लभ्यते। चि धातोः यङ्लुवन्तः चेचि, मलयाली भाषायां चेचि अर्थात् भगिनी। अस्तु तर्हि चेचि इति लभ्यते। तर्हि अत्र यदि चस्य कः इति उच्यते तर्हि उभयत्रापि कत्वं स्यात्, निकेकायः इति स्यात्। परन्तु चेचि इत्यत्र आरम्भे यः चकारः वर्तते, आदिश्चकारः यः वर्तते यङ्लुकि तस्य एव कत्वं भवति। अतः निकेचायः इत्येव भवति। पुनः पुनः राशीकरणम् इति कोमयानां निकेचायः इति भावः। एवं यङ्लुकि सर्वत्रापि नाम अन्येषु अर्थेष्वपि अवगन्तव्यं भवति यदि तथा अर्थं पुरस्कृत्य प्रयोगः विवक्षितः तर्हि सम्यक् इति अयं कश्चन विशेषः। नाम आदिग्रहणसिद्धम् अत्र विशेषतया अस्माभिः दृष्टम्। ततः अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। सङ्घे चानौत्तराधर्ये इति भवति। सङ्घे इति सप्तम्यन्तं भवति, च इति अव्ययपदं भवति। ततः अनौत्तराधर्ये इति सप्तम्यन्तं भवति। तत्र उत्तरे च अधरे च उत्तराधराः इतरेतरयोगद्वन्द्वः भवति। उत्तराधराणां भावः औत्तराधर्यं, न औत्तराधर्यम्
अनौत्तराधर्यं तस्मिन् अनौत्तराधर्ये एवं विग्रहः ज्ञेयः। निवासजिति शरीरोपसमाधानेष्वादेश्च कः इत्यतः आदेः कः इत्यनुवर्तते। हस्तादाने चेरस्ते इत्यतः चेः इत्यनुवर्तते। पदरुजविषस्पृशो घञ् इत्यतः घञ् इत्यनुवर्तते। अकर्तृचकारके संज्ञायां भावे धातोः प्रत्ययः परश्च इति सर्वमत्र सम्बध्यते। मूले कथयति चेर्घञ् आदेश्च कः व्याख्याता कथयति चेर्घञ् इति शेषपूर्णमिदं चेर्घञ् स्यात् सङ्घे वाच्ये न तु औत्तराधर्ये इत्यर्थः। उत्तराधरयोर्भावः औत्तराधर्यं शेङ् भवति। ततः भिक्षुनिकायः इत्युच्यते। तर्हि अत्र नीपूर्वकात् चिधातो घञ् निकायः नाम सङ्घार्थः विवक्षितः भवति। प्राणिनां समूहः सङ्घः प्राणिनां समूहः सङ्घः भवति। कथयति व्याख्यानमेव अत्र शरणं नाम लक्ष्यानुरोधेन एवं व्याख्यानं क्रियते। सम्यक्। ततः अनौत्तराधर्ये किम् इति दलकृत्येन अनौत्तराधर्यार्थः अपि स्फुटः भविष्यति। नाम तत्र औत्तराधर्यं नाम उपरि अधः च जायमानत्वं। तद् वस्तुतः समुदायः अथवा सङ्घः यः भवति सः प्राणिनां समूहः सङ्घः इत्युच्यते। तत्र कश्चन धर्मविशेषः भवति प्राणिषु। पशुषु अथवा प्राणीतरजनेषु औत्तराधर्यत्वं जायमानं भवति। नाम उत्तरं नाम अत्र ऊर्ध्वम् अथवा उपरि अथवा अधरं नाम अधः इति अर्थः वक्तुं शक्यः। तदेव कथयन्नस्ति अग्रे तत्र कोष्ठकेषु कोष्ठकयोः पाठः दृश्यते खलु स्तन्यपानादौ उत्तराधरभावेन शेरते इति। सूकरनिचयः नाम सूकराणां तत्र समूहविशेषः यः वर्तते तेषु नाम ते स्तन्यपानादौ नाम सूकरीया भवति तस्याः क्षीरपानादौ तस्याः अपत्यानि अथवा सा स्वयं सूकरी अव्यवस्थितरीत्या उत्तराधरभावेन शयनं कुर्वन्ति इति। मानवेषु तु तादृशम् औत्तराधर्यं न भवति। अत्र कश्चन विधिः कश्चन नियमः कश्चन धर्मः भवति। औत्तराधर्यत्वम् अत्र गम्यमानं न भवति। अनौत्तराधर्यत्वं प्राणिषु भवति इति कृत्वा तत्र एव अयम् अनौत्तर्ये गम्यमाने एव अयं घञ् भवति इति भावः। औत्तराधर्ये तु न भवति। अत एव तत्र सूकरनिचयः इति अजैव भवति न तु घञ् भवति इति भावः। अग्रे कथयति सङ्घे किं ज्ञानकर्मसमुच्चयः इति। एवं खलु ज्ञानकर्मसमुच्चयः नाम ज्ञानस्य कर्मणः च समुच्चयः एकत्रीकरणम्। एवं खलु अतः प्रकृते सङ्घार्थः नास्ति इति कृत्वा प्रकृते घञ् अपि न भवति अजैव भवति इति भावः। ज्ञानकर्मसमुच्चयः इत्येव तत्र उच्यते इति अयं विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति कर्मव्यतिहारे मूले पश्यामश्चेत् कर्मव्यतिहारेण च स्त्रियां कर्मव्यतिहारे इति सप्तम्यन्तं भवति णच इति प्रथमान्तं भवति स्त्रियाम् इति
सप्तम्यन्तं भवति। कर्मणः व्यतिहारः कर्मव्यतिहारः, एवं खलु? पश्यामः। व्याख्याता किं कथयति? कर्मव्यतिहारः क्रियाविनिमयः, पूर्वमपि पठितः वर्तते। क्रियाविनिमयः परस्परकरणं, क्रियाविनिमयः नाम परस्परकरणम् इति भावः। तस्मिन् विषये धातोरणच् स्यात् स्त्रीत्वे गम्ये। अत्र अकर्तृजकारके इति तु नानुवर्तते। कुतः? व्याख्यानादिति बोधः इति बोध्यं। व्याख्यानं च लक्ष्यानुरोधेन, नाम तादृशाः शब्दाः न लभ्यन्ते यत्र अकर्तरि च कारके अपि अत्र घञ् स्यात्, अतः भावे इत्येव। अग्रे कथयति? व्यावक्रोशी इति। अस्तु, पश्यामः। मूले किं कथयति? स्त्रीलिङ्गे भावेणच्, तावदेव। न, सूत्रार्थः उक्तः एव, स्पष्टः एव अस्ति, व्याख्यात्रापि उच्यते। इति, यद्यपि अग्रे उदाहरणं व्यावक्रोशी इति साधनीयं वर्तते, परन्तु ततः अपि पूर्वं पञ्चमाध्यायस्य एकं सूत्रं, अत्र सप्तमाध्यायस्य च अपरं सूत्रम् इतोपि अस्माभिः पठनीयं वर्तते। णच् विधायकं सूत्रं एतावता केवलं पठितं। सम्यक्। अग्रे पञ्चमाध्यायस्थं सूत्रं पठामः अधुना। तद्धितप्रकरणस्थं सूत्रं भवति णचः स्त्रियामञ्। तद्व्याख्यात्र न गृहीतं स्पष्टत्वादेव। तत्र णचः इति पञ्चम्यन्तं भवति, स्त्रियाम् इति सप्तम्यन्तं भवति, ऐ इति प्रथमान्तं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्चयते अधिकाराः तत्र लभ्यन्ते। णच् प्रत्ययान्ताः ये शब्दाः अथवा यानि प्रातिपदिकस्वरूपाणि, यानि प्रातिपदिकानि वा, तेभ्यः स्त्रीलिङ्गे अञ् इति प्रत्ययः भवति। णचः प्रसङ्गः अत्र कृत्सु उपस्थितः इति कृत्वा तद्धितप्रत्ययान्तं तद्धितप्रकरणे पठितं सूत्रम् अत्र सम्बन्धविशेषं पुरस्कृत्य पठ्यमानं वर्तते। सम्यक्। एवं तर्हि णजन्तात् स्त्रियाम् ऐं भविष्यति, पुनः अञन्तलक्षणः ङीप् टिड्ढाणैद्वयसजित्यनेन भविष्यति व्यावकरोषि इत्यादिषु। तदग्रे पठिष्यामि। इदानीम् अग्रे उच्यते, अग्रे पुनः एकं सूत्रं वर्तते। न कर्मव्यतिहारे इत्यस्ति। न इति अव्ययपदं भवति, कर्मव्यतिहारे इति सप्तम्यन्तं भवति, कर्मणः व्यतिहारः कर्मव्यतिहारः षष्ठी इति समासः भवति। सम्यक्। प्रकृते अष्टाध्याय्यां वयं यदि एतत् क्षेत्रं पश्यामः तर्हि इतः पूर्वम् ऐजागमप्रसङ्गः वर्तते। नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्यामैच् द्वारादीनाञ्च न्यग्रोधस्य च केवलस्य, इमानि सर्वाणि अपि सूत्राणि पूर्वं पठितानि वर्तन्ते। ततः न कर्मव्यतिहारे इति अस्ति सूत्रम्। अतः तत्रत्यः अनुवृत्तिप्रसङ्गः बुद्धौ स्थापनीयः, ततः इदं सूत्रं पठनीयं। किम् उच्यते? अत्र ऐज् न स्यात्। प्राक्तनसूत्रैः येषु निमित्तेषु ऐजागमः उच्यते तदत्रापि वर्तते इति कृत्वा सः ऐजागमः कर्मव्यतिहारार्थे प्राप्तः अत्र न भवति इति भावः। सम्यक्। अतः व्यावक्रोशी इति अत्र तदेव णच् प्रत्यय वि अव इति उपसर्गद्वयपूर्वकात् व्यवकृशधातोः णच् भवति। सम्यक्। ततः लघुपदगुणः भवति व्यवक्रोश इति जायते। णचः स्त्रियामयि ततः ऐं भवति, तद्धितेषु जामादित्यनेन वृद्धिः भवति। ऐजागमः वृद्धिं प्राप्य प्राप्तः आसीत्, परन्तु न कर्मव्यतिहारे इत्यनेन निषेधः कृतः। तद्धितेषु जामादित्यनेन वृद्धौ सति व्यावक्रोश
अ यस्य इत्यनेन अकारलोपः व्यावक्रोश टिड्ढाण इत्यनेन ङीप् पुनः अलोपः यस्य इत्यनेन व्यावक्रोशि व्यावक्रोश्यो व्यावक्रोश्य इत्यादीनि रूपाणि अत्र भवन्ति। सम्यक्। एवमेव व्यावहासी अत्र वि वि अपि च अव इति एतद् उपसर्गद्वयपूर्वकात् हसधातोः णच् अतोपधायः इत्यनेन वृद्धिः व्यवहास पुनः णचः ऐ तदेव वृद्धिः ऐजागमः वृद्धिं प्रबाध्य प्राप्तः नैवाभ्याम् इत्यनेन तस्य न कर्मव्यतिहार इत्यनेन निषेधः पुनः तद्धितेषु जामादि इत्यनेन आदिवृद्धिः भवति। सर्वापि प्रक्रिया पूर्वदेव व्यावहासी इति ण्यन्तं सिद्धं भवति रूपम्। सम्यक्। तर्हि कर्मव्यतिहारार्थः अत्र गम्यमानं वर्तते। नाम मिथः दृष्ट्वा वा हसनं करोति अथवा मिथः दृष्ट्वा वा आक्रोशं करोति इति आक्रोशः इति एतादृशः अर्थः अत्र भवति। करोति इति न, मिथः आक्रोशः, मिथः परस्परं हासः, परन्तु स्त्रियाम् अयं प्रयोगः प्रवर्तते इति विशेषः। भावे च अत्र प्रत्ययः वर्तते इत्यपि स्मर्तव्यं। व्याख्याता कथयति व्यावक्रोशि इति परस्परं निन्दक इत्यर्थः। निन्दकः इति कथयामः चेत् तर्हि तु तत्र णुल् कस्मिन् अर्थे वक्तव्यः, कर्तृर्थे इति वक्तव्यं भवति, परन्तु अत्र तु भावे भवति इत्युक्तं खलु। नाम अकर्तृचकारक इति नानुवर्तते इत्युक्तं खलु। व्यावहासि इति परस्परं हासक इत्यर्थः। उभयत्रापि न च स्त्रियाम इति स्वार्थिकः ऐं तद्धितः इति। सः स्वार्थे वर्तते। टिड्ढाण इति ङीप् अस्तु इति कश्चन विशेषः अत्र वर्तते। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्वण्णैर्महर्षिभिरहरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे उत्तरकृदन्तप्रकरणस्यास्य अयं षष्ठः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।